विस्तीर्णप्रतिरे अशङ्कनृकृते आकारेऽपि निःशब्दनिस्पृहं भो गङ्गे कथं नु गङ्गे वह शनिशम् विस्तीर्णप्रतिरे अशङ्कनृकृते आकारेऽपि निःशब्दनिस्पृहं भो गङ्गे कथं नु गङ्गे वह शनिशम् नैतिकतां प्रस्खलितां मानवतां च अधोगतां प्रेक्ष्यापि निर्लज्जं प्रवाहः कथम् विस्तीर्णप्रतिरे अशङ्कनृकृते आकारेऽपि निःशब्दनिस्पृहं भो गङ्गे कथं नु गङ्गे वह शनिशम् ज्ञानहीने अक्षररहिते लक्ष्यमाने निरन्नजने मौनं च कुतस्तन् नेतृहीने व्यक्तो यदि स्याद् व्यक्तिवादः समाजुभूयः व्यक्तित्वहीनः कस्मात् न प्रध्वंससे स्रस्तजनान् सहस्रवर्षै ऐतिह्योदीरितै च मन्त्रै पुनः नव्यभारतं सुसङ्ग्रामिकं सर्वाग्रगमं करोषि न किमर्थम् विस्तीर्णप्रतिरे अशङ्कनृकृते आकारेऽपि निःशब्दनिस्पृहं भो गङ्गे कथं नु गङ्गे वह शनिशम् त्वं हि यदि जह्नुनन्दिनी तत्पितृत्वं किल नाममात्रम् त्वं हि यदि जह्नुनन्दिनी तत्पितृत्वं किल नाममात्रम् नो चेत् न प्राणेषु प्रेरणा कथम् उन्मत्तधरां कुरुक्षेत्ररूपाम् उन्मत्तधरां कुरुक्षेत्ररूपाम् आलिङ्ग्य हि घोरं न निद्रायमाणं भीष्मशमं भारतप्रसूतं जागरयसि कथम् विस्तीर्णप्रतिरे अशङ्कनृकृते आकारेऽपि निःशब्दनिस्पृहं भो गङ्गे कथं नु गङ्गे वह शनिशम् विस्तीर्णप्रतिरे अशङ्कनृकृते आकारेऽपि निःशब्दनिस्पृहं भो गङ्गे कथं नु गङ्गे वह शनिशम्